इयं शुभावार्ता संचिका संख्या 33 प्रवाचकः सुदर्शनः नारायणः भारतस्य छत्तीसगढ़ राज्यस्य दंतेवाड़ा जनपदः नक्सल प्रभावी क्षेत्रम् अस्ति इति सर्वविदितमेव तत्र आदिवासी महिलानां स्थिति विषयः अपि सर्वैः ज्ञातः अस्ति तत्रत्या एव एका आदिवासी महिला सविता इत्यभिधेया या शासनस्य वैद्युत रिक्षा योजनायां सहभागितां कृत्वा स्वजीवने गतिशीलतां स्वातंत्र्यं आत्मसम्माननं समृद्धिं च समर्जितवती न केवलं आत्मनः अपि तु तत्क्षेत्रीयानां महिलानां विकासाय अन्याः महिलाः अपि योजनायां सहभागितायै प्रेरितवती फलतः आदिवासी समाजस्य नैकाः महिलाः योजनालाभं स्वीकृत्य आत्मनिर्भराः सञ्जाताः प्रधानमन्त्रिणा नरेन्द्र मोदिना मन की बात इत्यस्मिन् कार्यक्रमे अपि सविता इत्येषा भृशं प्रशंसिता आसीत् तदीयजीवनस्य 23 वर्षे अस्याः पतिः एनां त्रिवर्षीयां च पुत्रीं परित्यक्तवान् तस्मिन् संकटकाले सविता जीवितुम् अवसरान् अन्विष्यन्ती शासनस्य दन्तेश्वरी सेवां चित्वा दन्तेवाड़ा क्षेत्रस्य आदिवासी महिलाभ्यः प्रेरणा स्रोत स्वरूप अजायत ताः अपि शासनस्य योजनाम् आधृत्य वैद्युत रिक्षायानानि स्वीकृत्य यानचालनम् आरब्धवत्यः वैद्युत रिक्षायानम् अस्य क्षेत्रस्य महिलाभ्यः धनार्जनस्रोतो रूपम् एव न अपि तु छात्रेभ्यः रोगिभ्यः गृहिणीभ्यः अन्ययात्रिभ्यश्च सौविध्ययुतं सिद्धम् अनेन दूरवर्ती ग्राम्यक्षेत्राणि नगरैः सह सम्पृक्तानि सन्ति अस्मिन् क्षेत्रे 65 अधिकयानानि यात्रायै सन्ति सुलभानि एतादृशैः दृढसङ्कल्पैः कार्येच्छाशक्त्या च आदिवासी महिलाः आत्मसम्माननं समृद्धिं च अवाप्नुवन्ति इति तु शुभा वार्ता।